वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अथ पञ्चमोऽध्यायः। ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानम्। ॐ घण्टाशूलहलानिशङ्कमुसले चक्रं धनुस्सायकम् अस्ताब्जैर्दधतीं घनान्तविलसच्शीतांशुतुल्यप्रभाम् गौरीदेहसमुद्भवान् महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम्। ॐ क्लीं ऋषिरुवाच। You can start Sonali ji, followed by Geeta ji and Renuka ji, and finally Arvind ji. Chandra ji won't be able to chant, right? Yeah, she's I'm not. unable to chant today, please. I'll listen. Thank you. अथ पञ्चमोऽध्यायः। ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानम्। ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् हस्ताब्जैर्दधतीं घनान्तविलसच्छीतांशुतुल्यप्रभाम् गौरीदेहसमुद्भवां त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम्। ॐ क्लीं ऋषिरुवाच। अथ पञ्चमोऽध्यायः। ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानम्। ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् अस्ताब्जैर्दधतीं घनान्तविलसच्छीतांशुतुल्यप्रभाम् गौरीदेहसमुद्भवां त्रिजगताम् आधारभूतां महापूर्वामत्र सरस्वतीम् अनुभजे शुम्भादिदैत्यार्दिनीम्। ॐ क्लीं ऋषिरुवाच। It is me or Renuka ji? Renuka ji. Okay, sorry. ॐ पञ्चमोऽध्यायः। ॐ अस्य श्री उत्तरचरित्रस्य
रुद्र ऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमा शक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुसायकम् अस्ताब्जैर्दधतीं घनान्तविलसत् चीतां शुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महापूर्वामत्र सरस्वतीम् अनुभजे शुम्भादिदैत्याधिनीम् ॐ क्लीं ऋषिरुवाच ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् हस्ताब्जैर्दधतीं विलसच्छीतां शुतुल्यप्रभां हस्ताब्जैर्दधतीं घनान्तविलसच्छीतां शुतुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् ॐ क्लीं ऋषिरुवाच श्लोक नंबर 91 ऋषिरुवाच नैव तादृक् क्वचिद्रूपं दृष्टं केनचिदुत्तमम् नैव तादृक् क्वचिद्रूपं दृष्टं केनचिदुत्तमम् ऋषिरुवाच नैव तादृक् क्वचिद्रूपं दृष्टं केनचिदुत्तमम् ऋषिरुवाच नैव तादृक् क्वचिद्रूपं दृष्टं केनचिदुत्तमम् ऋषिरुवाच नैव तादृक् क्वचित् रूपं दृष्टं केनचित् उत्तमम् नैव तादृक् क्वचित् रूपं दृष्टं केनचित् उत्तमम् ऋषिरुवाच नैव तादृक् क्वचिद्रूपं दृष्टं केनचिदुत्तमम् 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 ज्ञायतां काप्यसौ देवी गृह्यतां च सुरेश्वर ज्ञायतां काप्यसौ देवी गृह्यतां च सुरेश्वर ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर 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 न्यायतां काप्यसौ देवी गृह्यतां चासुरेश्वर न्यायतां काप्यसौ देवी गृह्यतां चासुरेश्वर ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर नैव तादृक् क्वचिद्रूपं दृष्टं केनचिदुत्तमम्
ज्ञायतां काप्यसौ देवी गृह्यतां च सुरेश्वर. Yes, one time is enough. Sonaliji. Hello. Should I say, Sharanji? Am Sorry, I audible now? Am I audible, first of all? Yes, You sir. are Yes, audible. sir. Yes, yes, I chanted once. Did you hear? yes, Yes, yes. Yeah, then Sonaliji, you have to Yes, chant. sorry, Sharanji. My internet Was is my spotty. It voice just came back. clear, Sharanji, when I said that? Yes, yes. Yes, Nyayatam kapya sau. yes, yes. Okay, all right. Sharanji, can you please chant one more time? नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गृह्यतां च सुरेश्वर. नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर. नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर. नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमम् ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर. नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर. नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमं न्यायतां काप्यसौ देवी गृह्यतां चासुरेश्वर. नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमं न्यायतां काप्यसौ देवी गृह्यतां चासुरेश्वर. नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर. नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर. तादृक् उत्तमं रूपं क्वचित् केनचित् न दृष्टम् एव. असुरेश्वर असुरेश्वर असुराणाम् ईश्वर असुरेश्वर. हे असुरेश्वर, असौ देवी सा ज्ञायतां गृह्यताम् अपि. So who is saying this? The Shumba and Nishumba, the Shumba and Nishumba is Asura. Their Brityo, the previous shloka we saw. Chandamundo Brityo. Tau Ambikam Tadarshya, they saw the Ambika. So they report this to Shumba and Nishumba. Hey Sureshwara. So Uttamam Tadrika Uttamam Rupam, such a beautiful form. By Kenachita, by anyone, Kochit, anywhere, has not been seen. Therefore, Asau Devi, Ka, who is she? Nyayatam, Gurgyatam, no, and bring her. So, bring her, these messengers, they report, they tell. Then, further, Triratnamati Charvangi Dhyotayanti Dishastvisha. Triratnamati Charvangi Dhyotayanti Dishastvisha. त्रिरत्नमति चार्वङ्गी द्योतयन्ती दिशस्त्विषा
स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्त्विषा स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती द्विषत्विषा स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्त्विषा स्त्रीरत्नमतिर्चार्वङ्गी द्योतयन्ती दिशस्त्विषा स्त्रीरत्नमतिर्चार्वङ्गी द्योतयन्ती दिशस्त्विषा स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्त्विषा स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति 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 सा तु तिष्ठति दैत्येन्द्र तान् भवान् द्रष्टुमर्हति सा तु तिष्ठति दैत्येन्द्र तान् भवान् द्रष्टुमर्हति सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति स्त्रीरत्नमती चार्वङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति श्रीरत्नमति चार्वङ्गी द्योतयन्ती द्विषस्त्विषा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति श्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र तान् भवान् द्रष्टुमर्हति स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र तान् भवान् द्रष्टुमर्हति स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति स्त्रीरत्नमति चार्वङ्गी is स्त्रीरत्नमति चार. How do you split this? Sriratnam Sandhi plus Ati Charvangi. Srinam Ratnam. She is the Ratnam jewel among these three, among the women. Ati Charvangi, that Ati exceeding. Charvangi is Charu plus Angi. Angaha Asya Asti iti Angin Shabda. But anyway, here Angi
That Angi, the one who has got Anga, the parts, features, and there are Charu, beautiful. It means the one she is beautiful, Ati exceedingly beautiful. Jyotayanti, she illuminating, shining. Shining all the dishaha, all the directions. Trisha with her, what is Trisha? With her luster. Twish Shabda, like Dvish Shabda and all we saw in the class. Thread or thread, thread or thread. Trisho, Trishaha, Twisham, Twisho, विसात्विभ्यां Twishaha, त्रिभिः Twisha, Tritiya Bhakti. Twisha, Dishaha, Dishaha is Tritiya Bhakti. Bhagavachanam, it is karma. So Twisha, Sa, Disham, Jyotayanti, she cast to illuminate, she illumines, cast to shine. It means she illumines all the quarters by her luster. Hey Daityendra, Sambodhana, Satishtati, like that. Like that she is. Tam, that is Devi, Bhavan, you, Drashtam, Arugati, you ought to see her, you must see her. He says. Then they say, the two people, Mrityau. यानि रत्नानि मनयो गजाश्वादीनि वै प्रभो यानि रत्नानि मनयो गजाश्वादीनि वै प्रभो यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो यानि रत्नानि मनयो गजाश्वादीनि वै प्रभो यानि रत्नानि मनयो गजाश्वादीनि वै प्रभो यानि रत्नानि मणयो गजास्वादीनि वै प्रभो यानि रत्नानि मणयो गजास्वादीनि वै प्रभो यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भवन् भान्ति ते गृहे त्रैलोक्ये तु समस्तानि साम्प्रतं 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 भान्ति ते गृहे यानि रत्नानि मनयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे यानि रत्नानि मनयो गजाश्वादीनि वै प्रभो त्रैलोके तु समस्तानि साम्प्रतं भान्ति ते गृहे यानि रत्नानि मनयो गजाश्वादीनि वै प्रभो त्रैलोके तु समस्तानि साम्प्रतं भान्ति ते गृहे यानि रत्नानि मणयो गजास्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे यानि रत्नानि मणयो गजास्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे
यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे त्रैलोक्य यानि रत्नानि मनयः गज अश्वादीनि समस्तानि वर्तन्ते ते तव गृहे ते गृहे इदानीं साम्प्रति भान्ति, because he has conquered all the lokas, for all the jewels and diamonds, whatever is there in other loka, Gaja, Ashwa, etc. Are there now his possession. It is with him. Therefore, why do you leave this woman also? Make it yours. That is how they say. Airavatah samanito gajaratram purandarat. Airavatah samanito gajaratram purandarat. ऐरावतः समानीतो गजरत्नं पुरन्दरात् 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 पारिजाततरुश्चायं तथैवोच्चैश्रवाहयः पारिजाततरुश्चायं तथैवोच्चैश्रवाहयः पारिजाततरुश्चायं तथैवोच्चैश्रवाहयः पारिजाततरुश्चायं तथैवोच्चैश्रवाहयः पारिजाततरुश्चायं तथैवोचैश्रवाहयः पारिजाततरुश्चायं तथैवोचैश्रवाहयः पारिजाततरुश्चायं तथैवोचैश्रवाहयः पारिजाततरुश्चायं तथैवोचैश्रवाहयः पारिजाततरुश्चायं तथैवोच्चैश्रवाहयः पारिजाततरुश्चायं तथैवोच्चैश्रवाहयः ऐरावतः समानीतो गजरत्नं पुरन्दरात् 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 पारिजाततरुश्चायं तथैवोचैश्रवाहयः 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 ऐरावतः समानीतो गजरत्नं पुरन्दरात्
पारिजाततरुश्चायन् तथैवोच्चैश्रवाहयः ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायन् तथैवोच्चैश्रवाहयः ऐरावतः पुल्लिंग, therefore samanitah, samyik anitah, they have brought. And Gajaratnam, Gajanam Ratnam, the jewel among the elephants is Airavata. So Gajaratnam, Airavataha, Samanitaha, Purandarat means Indra Lokat, from Indrat. Then Parijata Taruhu, that also. Parijata Vrikshascha, Ayam Parijata Vrikshascha, Tata Eva. What is Tata Eva? What is Pridasandhi? Tataivo Chai Shavahayah. Uchcheshavaha. Uchcheshavaha. The Tata horses. Eva. Tata Eva. Uchchaihi Shavaha. No, it is one word. Uchchai Shavas Sakaranta Shabda. Like Nachiketas, Nachiketa, Nachiketaso, Nachiketasaha. So Uchchai Shavaha, don't split. It is Uchchai Shava is only is Uchchai not it is not Uchchaihi and Shravaha you cannot split. you cannot split them. Mhm. So Uchchai Shavaha, but not Pratama Vibhakti Bhagavachanam, like Nachiketaha, Nachiketaso, Nachiketasaha. So no Uchchai Shavaha, only Sekavachanam, because Ayaha is horse, Ashvaha. So Uchchai Shavaha, Ayaha, whose name is Uchchai Shavaha. So Uchchai Shavaha, not Bhagavachanam, it is Ekavachanam. It's the name of the horse. That also brought from Devaloka, Indraloka. Vimanam Hamsa Sanyuktametat Tishtati Tengane. Vimanam Hamsa Sanyuktametat Tishtati Tengane. विमानं हंससंयुक्तम् एततिष्ठति तेऽङ्गणे विमानं हंससंयुक्तमेततिष्ठति तेऽङ्गणे विमानं हंससंयुक्तं एततिष्ठति तेऽङ्गणे विमानं हंससंयुक्तं एततिष्ठति तेऽङ्गणे विमानं हंससंयुक्तमेतत्तिष्ठति तेऽङ्गणे विमानं हंससंयुक्तमेतत्तिष्ठति तेऽङ्गणे विमानं हंससंयुक्तम् एतत्तिष्ठति तेऽङ्गणे विमानं हंससंयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतम् रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतम् रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतम् रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतम् रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतम् रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतम् रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतं रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतम् रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतं रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतम् विमानं हंससंयुक्तमेतत्तिष्ठति तेऽङ्गने रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतम् विमानं हंससंयुक्तमेतत्तिष्ठति
संयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतम् विमानं हंससंयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतम् विमानं हंससंयुक्तं एतत् तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतम् विमानं हंससंयुक्तं एतत् तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतम् विमानं हंससंयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद्वेदसोद्भुतम् विमानं हंससंयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद्वेदसोद्भुतम् विमानं हंससंयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतम् विमानं हंससंयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतम् Tengane tava angane in your courtyard, yard, angane, near ground. Vimanam iha neetam. What Vimanam? Amsa yusanyuktam, which is yoked with Amsa. Etat tishtati tava angane. Ratnabhutam it is. It is Ratnabhutam. That Vimanam. Kasya Tadvimanam Yada Puram Asit Vedasaha Adbhutam. Vedasaha, last class we saw Vedaha, Vedaso, Vedasaha, Vedasaha Shashti Bhakti. That Vedas is Chaturmukha Brahmaji. Vedaha Pratama Bhakti. Uchai Shavaha Pratama Bhakti Ekavachanam. Vedaha Pratama Ekavachanam. So that Vedasaha is Shashti Bhakti. So that which belongs to Adbhutam Vimanam belongs to Brahmaji. Now it is with you. Tishtati Tava Angane, Etat Vimanam, Te Angane, Tava Angane, Amsa Yuktam, Ratnabhutam, Adbhutam, It Ratna Vimanam, Purvam, Vedasaha Abhavat, Idanim, Te Angane, Tava Angane, Tishtati. Then Nidhiresh Padmas Samanito Dhaneshwarat. Nidhiresh Padmas Samanito Dhaneshwarat. निधिरेश महापद्मः समानीतो धनेश्वरात् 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 Kinjal Kinim Dado Chabdirmala Mamlana Pankajam. Kinjal Kinim Dado Chabdirmala Mamlana Pankajam. किञ्जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजाम् किञ्जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजाम्
किं जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजाम् किं जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजाम् किञ्जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजाम् किञ्जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजाम् किञ्जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजाम् किञ्जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजाम् निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीं ददौ चाभिर्मालामम्लानपङ्कजाम् निधिरेष महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजाम् निधिरेष महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजाम् निधिरेश महापद्मः समानीतो धनेश्वरात् किं जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजाम् निधिरेश महापद्मः समानीतो धनेश्वरात् किं जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजाम् निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीं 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 ददौ चाब्धिर्मालामम्लानपङ्कजाम् एषः निधिः निधिः एषः महापद्मः. You would have seen in our the temples, old temples in South India. There will be two nidhi, Sangha nidhi, Shanka nidhi, not Sangha. In Tamil they write Sangha. It is Shanka. Shanka nidhi, Padma nidhi. Have you seen? It will be in the temple like two Dwarapalakas. Shanka nidhi Yeah. and Padma nidhi. In Tamil script they would have written Sangha nidhi, Padma nidhi, not Sangha. Shanka. Shanka nidhi, Padma nidhi. Like a treasure. So it is referring to the nidhi, the treasure of Kubera, Lord Kubera, and the two nidhi, Padma nidhi. Padma nidhi is, it represents vriddhi, growth. That is, from one you get multiply and get more and more wealth. That Padma nidhi. Padma is lotus, so it has got many symbolic meaning also. So that is the money, Shankanidhi, the money which is earned purely, not in a corrupt way. Similarly, Padmanidhi, Padma meaning lotus. So that itself represents the lotus as it blooms. Similarly, that nidhi which gets multiplied. So every kingdom also has got like the two nidhi, Shankanidhi and Padmanidhi, the treasure. So Yesha Nidhi, yet Mahapadmaha, referring to that nidhi, that treasure, which is Dhaneshwara. Who is Dhaneshwara? Dhananam Ishwaraha is
Kubera only. Who else? So Dhaneshwarat, Kuberat, Samanitaha. So this person did not leave Kubera also. So yes, from Kubera, yes, usurped this Padmanidhi also, Mahapadmaha, Padmanidhi. Or Padmanidhi could be spiritual wealth also can be taken. But anyway, here it is not possible here because if they are spiritual, then why they go after a woman? So that Nidhi, Kubera has got many Nidhi, Nava-Nidhi. So one Nava-Nidayaha. So two Nidhis are very famous, Shankar Nidhi and Padma Nidhi. How the government maintain the treasure? So Mahapadmaha, Padma Nidhi is one of the treasure that symbolizes that the Nidhi gets multiplied, all in a proper way, dharmic way. Okay, then, and you will see the symbol also in the temple accordingly. Shankar, that I think that that is a servant of the Kubera or the Dwarapalaka will be holding Shankar. Another one will be represented by a human figure, holding a Padma Nidhi. They are in charge of the Nidhi, the treasure house of Kubera. So Padma Nidhi as well as the Shankar Nidhi. So Dhaneshwarat Kubera, this Mahapadmaha Samik Anitaha, this Padma Nidhi as that also you brought. Amlana Pankajam. Amlana Pankajam Kinjal Kinim Dadau Cha Abdihi Malam Amlana Pankajam. Amlana Pankajam Kinjal Kinim Malam Cha Dadau. So Abdihi is ocean. Abdihi. So Abdihi Dadau, ocean also gave you what? Mala, which has got Pankaja, which doesn't fade. Malam Amlana, Mlaidatu, Mlayati. From that we get Mlana, Glana. Remember in the class we saw Glanihi. Gaidatu, not Gai, Glai, Mlai, all are agent dhatu, first conjugation. So Bla to fade, Mlayati, Glayati, Gayati. So that mala which doesn't fade, who gave that ocean? That's Abdihi. That mala which has got the Padmajam, lotus mala, which the Abdihi, the ocean, has given Kinjal Kini with their petals and all the stems, filaments, etc. Kinjal Kinim qualifies this mala. Amlana Pankajam, Kinjal Kinim, Malam, Abdihi, the ocean, Dadau. Okay, so that evas. Next shloka. Chatram te varunam gehe kanjanasra vitishtati. Chatram te varunam gehe kanjanasra vitishtati. Chhatram te varunam gehe kanchanastra-vitiष्ठति. Chhatram te varunam gehe kanchanastra-vitiष्ठति. Chatram te varunam gehe kanchanastra-vitiष्ठति. Chatram te varunam gehe kanchanastra-vitiष्ठति. Chatram te varunangehi kanchanasravitishthati. Chatram te varunangehi kanchanasravitishthati. छत्रन्ते वारुणङ्गेः काञ्चनस्रावितिष्ठति छत्रन्ते वारुणङ्गेः काञ्चनस्रावितिष्ठति
तथा यं स्यन्दनवरो यः पुरासीत् प्रजापतेः तथा यं स्यन्दनवरो यः पुरासीत् प्रजापतेः तथायं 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 स्यन्दनवरो यः पुरासीत् प्रजापतेः छत्रं ते वारुदं गेहे काञ्चनस्रावितिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः छत्रं ते वारुणं गेहे काञ्चनस्त्रावितिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः छत्रं ते वारुणं गेहे काञ्चनस्त्रावितिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः छत्रं देवारुणं गेहे काञ्चनस्रावितिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः छत्रं देवारुणं गेहे काञ्चनस्रावितिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः छत्रं ते वारुणं गेहे काञ्चनस्रावितिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः छत्रं ते वारुणं गेहे काञ्चनस्रावितिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः छत्रं ते वारुणं गेहे काञ्चनस्रावितिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः छत्रं ते वारुणं गेहे काञ्चनस्रावितिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः Chatram is umbrella. Varunam, Varunasya idam Varunam. That belongs to Varuna. So that also is there in your house, Gehe. And in your house there is Kanchana Sravi. There is Sravi, Sruda, to first conjugation, Sravati, Srotaha, Sravanti. So there is shower of gold. Tata ayam Syandana. Syandana is chariot. Magati is Syandane Sito. Gita also first chapter, just Syandanam. And Varaha is, that is, which is superior, excellent, Varaha. That also, that Pura, Prajapatehe Asi, that which belongs to Prajapati. Now it is Tavagehe, in your house it is there. So yeah, nothing belongs to him. He has taken everything from other people. And claims to be his. Then 98. Where is the cursor? मृत्योरुत्क्रान्तिदा नाम शक्तिरीशत्वया हृता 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 मृत्योरुत्क्रान्तिदा नाम
शक्तिरीशत्वया कृता मृत्योरुत्क्रान्तिदानामशक्तिरीशत्वया हृता मृत्योरुत्क्रान्तिदानामशक्तिरीशत्वया हृता मृत्योरुत्क्रान्तिदानामशक्तिरीशत्वया हृता मृत्योरुत्क्रान्तिदानामशक्तिरीशत्वया हृता Is there any Patabheda in your book? Utkrantida or Utkrantita? What is that? Da only. Krantida is there. That is in fact, that is better. Utkrantim dadati iti utkratida. The one who gives utkranti helps you to utkranti. Kram means to go, to jump. I mean, who makes you leave you this body and jump to next janma. It means he who kills you, who gives you death. Utkrantim, who gives mrityu. Yama. So utkrantida is proper. Utkrantim dadati, mrityum dadati ityartha. Simple. Right. Asmat janmanaha anya janma dadati. Oh, by taking your life, right? That's why utkranti. Utkrantida is better. Upapada samasa it is. Okay. पाशस्सलीलराजस्य भ्रातुस्तव परिग्रहे पाशस्सलिलराजस्य भ्रातुस्तव परिग्रहे पाशस्सलिलराजस्य भ्रातुस्तव परिग्रहे पाशस्सलिलराजस्य भ्रातुस्तव परिग्रहे पाशसलिलराजस्य भ्रातुस्तव परिग्रहे पाशसलिलराजस्य भ्रातुस्तव परिग्रहे पाशसलिलराजस्य भ्रातुस्तव परिग्रहे पाशसलिलराजस्य भ्रातुस्तव परिग्रहे पाशस्सलिलराजस्य भ्रातुस्तव परिग्रहे पाशस्सलिलराजस्य भ्रातुस्तव परिग्रहे मृत्योरुत्क्रान्तिदानमशक्तिरीशत्वया हृता पाशस्सलिलराजस्य भ्रातुस्तव परिग्रहे मृत्योरुत्क्रान्तिदानामशक्तिरीशत्वया हृता पाशस्सलिलराजस्य भ्रातुस्तव परिग्रहे मृत्योरुत्क्रान्तिदानामशक्तिरीशत्वया हृता पाशस्सलिलराजस्य भ्रातुस्तव परिग्रहे मृत्योरुत्क्रान्तिधानामशक्तिरीशत्वया कृता पाशसलिलराजस्य भ्रातुस्तव परिग्रहे मृत्युरुत्क्रान्तिधानामशक्तिरीशत्वया कृता पाशसलिलराजस्य भ्रातुस्तव परिग्रहे मृत्योरुत्क्रान्तिदानामशक्तिरीशत्वया हृता पाशसलिलराजस्य भ्रातुस्तव परिग्रहे मृत्योरुत्क्रान्तिदानामशक्तिरीशत्वया हृता पाशसलिलराजस्य भ्रातुस्तव परिग्रहे मृत्योरुत्क्रान्तिदानामशक्तिरीशत्वया हृता पाशस्सलिलराजस्य भ्रातुस्तव परिग्रहे मृत्योरुत्क्रान्तिदानामशक्तिरीशत्वया हृता पाशस्सलिलराजस्य भ्रातुस्तव परिग्रहे मृत्योः क्रांतिदा नाम क्रांतिदा शक्तिः is the tool, so that is the pasha. Mrityoho krantida nama shaktihi, the shaktihi that what the Nitya Devata has got, danda shaktihi, that is
Isha. Isha is Sambodhana. Shaktihi, then Isha. Isha, oh Lord, that is Tvaya Hruta, you have Hruta, you have taken, brought by you. Karmani Priya. Tvaya Hruta, Shaktihi, Krantida Nama Shaktihi, Kasya Mrityoho, which belongs to Brahma. So, Krantida is the name of the Shakti, that the Danda, that Mrityu Devata holds. Then Pashaha also. Kasya Salila Rajasya Pashaha Rajasya. Rajasya word is not there in Rajan Shabda, but this is a compound. Compound, it will be like Akaranta Shabda. Salila Raja Shabda. Gara Raja, Maharaja. So like that, Raja Shabda, Akaranta. Salila Rajasya. Salim is water. Who is the king of water? Ocean. So Salila Rajasya, that is Lord of ocean, that is water. Who is that? Varuna Devata. Tasya Pashaha api is that Pasha, that which contains, which holds, which controls. That Pasha is under your brothers. Tava Bratahu Parigrahe is with your brother Shumba Nishumba. So your brother is having that Nishumba, right? So Nishumba. So then means he is talking to Shumba. How do you know? The next sloka says Nishumbhasyabdijatascha samastharatnajatayah. Nishumbhasyabdijatascha samastharatnajatayah. निशुम्भस्याधिजाताश्च समस्तारत्नजातयः निशुम्भस्याधिजाताश्च समस्तारत्नजातयः निशुम्भस्याब्धिजाताश्च समस्तारत्नजातयः निशुम्भस्याब्धिजाताश्च समस्तारत्नजातयः निशुम्भस्याब्धिजाताश्च समस्तारत्नजातयः निशुम्भस्याब्धिजाताश्च समस्तारत्नजातयः निशुम्भस्याब्धिजाताश्च समस्तारत्नजातयः निशुम्भस्याब्धिजाताश्च समस्तारत्नजातयः Vannirapi dadotubhyamagnishoche च वाससि. Vannirapi dadotubhyamagnishoche च वाससि. वह्निरपि ददौ तुभ्यमग्निशौचे च वाससि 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 Not Vagni. One But first time you said is correct. Vanhi ಅಥವಾ Vanni. It's okay. I think my tukam took over, Shamji. Sorry. Oh, okay. Sorry. I will stop at 100. Yes. Sorry. It's late for you. वह्निरपि ददौ तुभ्यम् अग्निशोचे च वाससि वह्निरपि ददौ तुभ्यम् अग्निशोचे च वाससि But good thing you will have Devi Mahatman dreams then. That's true. Yeah. वह्निरपि ददौ तुभ्यमग्निशौचे च वाससि वह्निरपि ददौ तुभ्यमग्निशौचे च वाससि निशुम्भस्याब्धिजाताश्च समस्तारत्नजातयः वह्निरपि ददौ तुभ्यमग्निशौचे च वाससि. निशुम्भस्याधिजाताश्च समस्तारत्नजातयः वह्निरपि ददौ तुभ्यमग्निशौचे च वाससि निशुम्भस्याब्धिजाताश्च समस्तारत्नजातयः वह्निरपि ददौ तुभ्यमग्निशौचे च वाससि निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः
वह्निरपि ददौ तुभ्यमग्निशौचे च वाससि निशुम्भस्य निशुम्भस्याभिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यमग्निशौचे च वाससि निशुम्भस्याब्दिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यमग्निशौचे च वाससि निशुम्भस्याब्दिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यमग्निशौचे च वाससि निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यमग्निशौचे च वाससि निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यमग्निशौचे च वाससि Abhijataha samastaha ratnajatayah nishumbhasya. Abdi is ocean, that which is born of ocean. So all the samastaha means all, everything, all the samastaha, all the ratnajatayah, all kinds of the gems. Now it is with your brother Nishumbhasya. And also Vannahi api dadu, Agni Bhagavan also gave Tubhyam to you. What? Agni Shauche cha Vasasi. Vasasi is Vasamsi Jirnani Yata Vighaya Navani Granati Naroparani. So Vasas Sakaranta, all connected to our previous class. Vasas Sakaranta, Shabdaha Napumsakalingaha, Vasaha Vasasi, Vasamsi, Vasaha Vasasi, Vasamsi. The word Vasasi referring to two clothes, a pair of clothes. Vasaha Vasasi, Vasamsi. That is Vasamsi Jirnani Yata Viha in Gita. So Agni Shauche, that is Shaucha, it is purified by Agni. Agni also has given you to dress, not from pothis or from Kumaran stores. It is purified by fire, not by soap or water. Clean, ever pure, has given you. Evam Daityendra Ratnani Samastanyahritani te. Evam Daityendra Ratnani Samastanyahritani te. एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते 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 स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते स्त्रीरत्नमेषां कल्याणी त्वया कस्मान्न गृह्यते स्त्रीरत्नमेषा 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 कल्याणी त्वया कस्मान्न गृह्यते Hey Daityendra, evam ratnani samastani ahritani te. All the best things of the universe, all now it is in your house.
you decorated your house with that. Then why don't you have this woman also who is Srinam Ratnam Esha Kalyani Kimartam Taya Kasmat? Why na Kasmat na Grigete? Why not you have this lady jewel also? This is Sriram Ratnam. Evam Daitendra Ratnani Samastanyahritani te Sriratnamesha Kalyani Tvaya Kasman Nagrigyate. Who tells this? That This messengers. Duta. That with that Duta. Two people. Shumba and Shumba, they are there. Here these are Chandamunda. Shumba and Shumba Sumarno, Chandamunda Sumarumatanga. Why described about the goddess, and now they will be after her and get killed finally. Yes, please do. एवं दैत्येन्द्र रत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते एवं दैत्येन्द्र रत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते एवं दैत्येन्द्ररत्नानि समस्तान्याकृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान् गृह्यते एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान् गृह्यते Arvindji. Arvind. एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते. Three is also has become a commodity, right? That idea is there, in the mind that time onwards and even now. So many ratnas and beautiful things are there in your house. Your house is decorated with excellent things. Why don't you have this woman also? Woman is a commodity. That's how the thought. This is what male chauvinism. Anyway, it is there. It is there from the very beginning. Probably now after 33% may change, huh? Om Purnamadav Purnamidam Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Yadakshara Padabrashtam Atrahinantu Yadbhavet Tatsarvam Kshamyatam Devi Prasida Parameshwari Om Tatsat Sarvam Brahmarpanamastu. Dhanyavadaha. हरि ओम जी धन्यवादः। धन्यवाद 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 धन्यवादः Dhanyavadaha. धन्यवाद शरण जी.